गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तवम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन् ऊर्ध्वसीदसादनम् ॐ महागणपतये नमः। हरि ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्वितं ब्रह्मासि त्वामेव साक्षात् आत्मासि नित्यं हृदं वाच्मि सत्यं वाच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवाधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवो उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधारातात् सर्वतो मां पाहि पाहि समां तात् त्वं वाङ्मयत्वं चिन्मयः त्वमानन्दमयत्वं ब्रह्ममयः त्वं सच्चिदानन्द अद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वतो जयते सर्वं जगदिदं त्वत्स्तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारिं वाक्पदीनि त्वं गुणत्रया अतीतः त्वम् अवस्थया अतीतः त्वं देहत्रया अतीतः त्वं कालत्रया अतीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवसुवरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वरपरतरः अर्धेन्दुलसितं तारेण हृदम् एतत्त्वम् अनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वरश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहितसन्धिः शेषगणेशविद्या गणकर्षिः निच्छ्रुत् गायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं क्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं क्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं क्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं क्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं क्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नो दन्ति प्रचोदयात् ॐ श्रीं ह्रीं क्लीं क्लौं गङ्गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा।